शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। आपदापमहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषदां कालदण्डनं रामचन्द्रं नमाम्यहम्। मनोज्जवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वादात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् अक्षरं पुंसां महापातकनाशनं। हरि ओम्। षष्टितमः सर्गः। सुग्रीवेणैव मुक्तस्तु हृष्टो दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं चाभ्यवादयत्। सप्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितैः शूरैर्दिवमेवोत्पपातः। स यथैवागतः पूर्वं तथैव त्वरितं गतः निपत्य गगनाद्भूमौ तद्वनं प्रविवेशः। स प्रविष्टो मधुवनं ददर्श हर्यूथपान् विमलानुत्थितान् सर्वान् मेहमानान् मधूदकम्। सतानुपागमद्वीरो बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लेक्ष्णमिदं हृष्टवदङ्गदम्। सौम्यरोषो न कर्तव्यो यदेभिरभिवारितः अज्ञानाद्रक्षिभिः क्रोधात् भवन्तः प्रतिषेधिताः। युवराजस्त्वमीशश्च वनस्यास्य महाबल मौर्क्ष्यात् पूर्वं कृतो दोषस्तं भवान् क्षन्तुमर्हसि। आख्यातं हि मया गत्वा पितृव्यस्य तवानघ इहोपयातं सर्वेषामेतेषां वनचारिणाम्। सत्वदागमनं श्रुत्वा सहैभिर्हर्यूथपैः प्रहृष्टो न तुरुष्टोऽसौ वनं श्रुत्वा प्रदर्शितम्। प्रहृष्टो मां पितृव्यस्ते सुग्रीवो वानरेश्वरः शीघ्रं प्रेषय सर्वांस्तानिति होवाच पार्थिवः। श्रुत्वा दधिमुखस्येदं वचनं श्लेक्ष्णमङ्गदः अब्रवीत्तान् हरिश्रेष्ठो वाक्यं वाक्यविशारदः। शङ्के श्रुतोऽयं वृत्तान्तो रामेण हर्यूथपाः तत्क्षमं नेह न स्थातुं कृते कार्ये परं तपाः। पीत्वा मधु यथा कामं विश्रान्ता वनचारिणः किं शेषं गमनं तत्र सुग्रीवो यत्र मे गुरुः। सर्वे यथा मां वक्ष्यन्ति समेत्य हर्यूथपाः तथास्मि कर्ता कर्तव्ये भवद्भिः परवानहम्। नाज्ञापयितुमीशोऽहं युवराजोऽस्मि यद्यपि अयुक्तं कृतकर्माणो यूयं दर्शयितुं मया। ब्रुवतश्चाङ्गदस्यैवं श्रुत्वा वचनमव्ययं प्रहृष्टमनसो वाक्यमिदमूचुर्वनौकसः। एवं वक्ष्यति को राजन् प्रभुः सन् वानरर्षभ ऐश्वर्यमदमत्तो हि सर्वोऽहमिति मन्यते। तव चेदं सुसदृशं वाक्यं नान्यस्य कस्यचित् सन्नतिर्हितवाक्ष्याति भविष्यच्छुभयोग्यताम्। सर्वे वयमपि प्राप्तास्तत्र गन्तुं कृतक्षणाः स यत्र हरिवीराणां सुग्रीवः पतिरव्ययः। त्वया ह्यनुक्तैर्हरिभिर्नैव शक्यं पदात्पदं क्वचित् गन्तुं हरिश्रेष्ठ ब्रूमः सत्यमिदं तु ते। एवं तु वदतां तेषामङ्गदः प्रत्यभाषत
बाढं गच्छाम इत्युक्त्वा खमुत्पेतुर्महाबलाः उत्पतन्तमनूत्पेतुः सर्वे ते हर्यूथपाः कृत्वाकाशं निराकाशं यन्त्रोत्क्षिप्ता इवाचलाः तेऽम्बरं सहसोत्पत्य वेगवन्तः प्लवङ्गमाः विनदन्तो महानादं घनावातेरिता यथा अङ्गदेह्यननुप्राप्ते सुग्रीवो वानराधिपः उवाच शोकोपहतं रामं कमललोचनं समाश्वसि हि भद्रं ते दृष्टा देवी न संशयः नागन्तुमिह शक्यं तैरतीते समये हिनः न मत्सकाशमागच्छेत् कृत्ये हि विनिपातिते युवराजो महाबाहुः प्लवतां प्रवरोऽङ्गदः यद्यप्यकृतकृत्यानामीदृशस्यानुपक्रमः भवेत् स दीनवदनो भ्रान्तविप्लुतमानसः पितृपैतामहं चैतत्पूर्वकैरभिरक्षितं न मे मधुवनं हन्यादहृष्टः प्लवगेश्वरः कौसल्या सुप्रजा रामसमाश्वसि हि सूरत दृष्टा देवी न सन्देहो न चान्येन हनूमता न ह्यन्यः कर्मणो हेतुः साधनेस्य हनूमतः हनूमतिः सिद्धिश्च मतिश्च मतिसत्तम व्यवसायश्च वीर्यञ्च सूर्ये तेजैव ध्रुवम् जाम्बवान्यत्र नेता स्यात् अङ्गदश्च बलेश्वरः हनूमांश्चाप्यधिष्ठाता न तस्य गतिरन्यथा मा भूश्चिन्ता समायुक्तः सम्प्रत्यमितविक्रम ततः किला शब्दं शुश्रावासन्नमम्बरे हनुमत्कर्मदृप्तानां नर्दतां काननौकसां किष्किन्धामुपयातानां सिद्धिं कथयतामिव ततः श्रुत्वा निनादं तं कपीनां कपिसत्तमः आयताञ्चितलाङ्गूलः सोऽभवद्धृष्टमानसः आजग्मुस्तेऽपि हरयो रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनूमन्तं च वानरम् तेऽङ्गदप्रमुखा वीराः प्रहृष्टाश्च मुदान्विताः निपेतुर्हरिराजस्य समीपे राघवस्य च हनूमांश्च महाबाहुः प्रणम्य शिरसा ततः नियतामक्षतां देवीं राघवाय न्यवेदयत् निश्चितार्थस्ततस्तस्मिन् सुग्रीवः पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतं बहुमानादवैक्षत प्रीत्या च रममाणोऽथ राघवः परवीरः बहुमानेन महता हनुमन्तमवैक्षत इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 64तमः सर्गः। अथ 65तमः सर्गः। ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमथ सीतायाः प्रवक्तुमुपचक्रमुः रावणान्तः पुरे रोधं राक्षसीभिश्च तर्जनं रामे समनुरागञ्च यश्चायं समयः कृतः एतदाक्षान्ति ते सर्वे हरयो रामसन्निधौ वैदेहीमक्षतां श्रुत्वा रामस्तोत्तरमब्रवीत् क्व सीता वर्तते देवी कथञ्च मयि वर्तते एतन्मे सर्वमाख्यात वैदेहीं प्रतिमानराः रामस्य गदितं श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनूमन्तं सीतावृत्तान्तकोविदम् श्रुत्वा तु वचनं तेषां हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यं वाक्यज्ञः सीताया दर्शनं यथा समुद्रं लङ्घयित्वाहं शतयोजनमायतम् अगच्छं जानकीं सीतां मार्गमाणो दिदृक्षया तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे
तत्र दृष्टा मया सीता रावणान्तः पुरे सती सन्न्यस्य त्वयि जीवन्ती राम राम मनोरथम् दृष्टा मे राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिरक्षिता प्रमदावने दुःखमासाद्यते देवी तथा दुःखोचिता सती रावणान्तः पुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणीधरा दीना त्वयि चिन्तापरायणा अधस्यय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया देवी कथञ्चित् काकुत्स्थत्वन्मना मार्गिता मया इक्ष्वाकुवंशविख्यातिं शनैः कीर्तयता नघ सा मया नरशार्दूलविश्वासमुपपादिता ततः सम्भाषिता देवी सर्वमर्थं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिश्चास्यास्तथा त्वयि एवं मया महाभागा दृष्टा जनकनन्दिनी उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभ अभिज्ञानं च मे दत्तं यथा वृत्तं तवान्तिके चित्रकूटे महाप्राज्ञवायसं प्रति राघव विज्ञाप्यश्च नरव्याघ्रो रामो वायुसुतत्वया अखिलेनेह यदृष्टमिति मामाह जानकी अयं चास्मै प्रदातव्यो यत्नात् सुपरिरक्षितः ब्रुवता वचनान्येवं सुग्रीवस्योपशृण्वतः एष चूडामणिः श्रीमान् मया सुपरिरक्षितः मनस्शिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्तुमर्हसि एष निर्यातितः श्रीमान् मया ते वारिसम्भवः एतं दृष्ट्वा प्रमोदिष्ये व्यसने त्वामिवानघ जीवितं धारयिष्यामि मासं दशरथात्मजा ऊर्ध्वं मासान्न जीवेयं रक्षसां वशमागता इति मामब्रवीत् सीता कृशाङ्गी धर्मचारिणी रावणान्तः पुरे रुद्धा मृगीवोत्फुल्ललोचना एतदेव मया ख्यातं सर्वं राघव यद्यथा सर्वथा सागरजले सन्तारः प्रविधीयताम् तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपूर्व्यात् वाचा सम्पूर्णं वायुपुत्रस्य शंसा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये सुन्दरकाण्डे 65तमः सर्गः। अथ 66तमः सर्गः। एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररुदोदसलक्ष्मणः तं तु दृष्ट्वा मणिश्रेष्ठं राघवः शोककर्षितः नेत्राब्जामश्रुपूर्णाभ्यां सुग्रीवमिदमब्रवीत् यथैव धेनुस्रवति स्नेहाद्वत्सस्य वत्सला तथा ममापि हृदयं मणिरत्नस्य दर्शनात् मणिरत्नमिदं दत्तं वैदेह्याश्वशुरेण मे वधूकाले यथा बद्धमधिकं मूर्ध्नि शोभते अयं हि जलसम्भूतो मणिः सज्जनपूजितः यज्ञे परमतुष्टेरदत्तस्य क्रेण धीमता इमं दृष्ट्वा मणिश्रेष्ठं यथा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्य वैदेहस्य तथा विभोः अयं हि शोभते तस्याः प्रियाया मूर्ध्नि मे मणिः अस्याद्य दर्शनेनाहं प्राप्तां तामिव चिन्तये किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिपासुमिव तोयेन सिञ्चन्ती वाक्यवारिणा इतस्तु किं दुःखतरं यदिमं वारिसम्भवम् मणिं पश्यामि सौमित्रे वैदेहीमागतां विना चिरञ्जीवति वैदेही यदि मासं धरिष्यति
क्षणं सौम्य न जीवेयं विना तामसि ते क्षणां नय मामपि तं देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च कथं सा मम शुश्रोणी भीरुः सती सदा भयावहानां घोराणां मध्ये तिष्ठति रक्षसां शारदस्तिमिरोन्मुक्तो नूनं चन्द्रैवाम्बुदैः आवृतं वदनं तस्या न विराजति राक्षसैः किमाह सीता हनुमंस्तत्त्वतः कथयाद्य मे एतेन खलु जीविष्ये भेषजेनातुरो यथा मधुरा मधुरालापा किमाह मम भामिनी मद्विहीना वरारोहा हनुमन् कथयस्व मे इत्यार्षे श्रीमद्रामायणे वाल्मीकीये सुन्दरकाण्डे षट्षष्टितमः सर्गः। स्वस्ति प्रजात परिपालयन्तां न्यायेन मार्गेण महीमहिंसा गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षति पर्जन्ति पृथिवी तच्चशालिनी तेषोऽयं शोभरहितो ब्राह्मणाः सन्तु निर्भयाः लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पते नमः। मंगलम कौसलेन्द्राय महनीय गुणाब्धिये चक्रवर्ती तनुजाय सार्वभौमाय मंगलम। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा अनुष्कृतो स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। हरि ओम्।